विष्टितम् इति क्षेत्रं तदा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावयोपपद्यते प्रकृतिं पुरुषं चैव विद्यन्नादि उभावसि विकारं च गुणां चैव विद्धि प्रकृति संभवान् कार्यकरण कर्तृत्वे हेतु प्रकृतिरुच्यते पुरुषः सुख दुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदसञ्चो निजन्मसु उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तो देहिस्मिन् पुरुषः परः एवं च वेति पुरुषं प्रकृतिं च गुणैः सर्वथा वर्तमानोऽपि न स भूयोऽपि जायते ज्ञानेत्मनि पश्यन्ति केचिदात्मनामात्मना अन्य सांख्येन योगेन कर्मयोगेन चापरे अन्येतेव जानन्तः श्रुत्वानेभ्य उपासते तेऽपि चातिरन्तमेव मृत्युं श्रुतिपरायणाः यावत् छायायते किञ्चित् सत्त्वं स्थावरजङ्गमम् क्षेत्र क्षेत्रज्ञ संयोगात् तद्विद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्र विनश्यन्तं यः पश्यति स पश्यति पश्यन्नि सर्वत्र समवस्थितमीश्वरं न हीनस्यात्मनात्मानं ततो याति परां गतिं प्रकृतैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तदात्मानम् अकर्तारं स पश्यति यदा भूतपृथग्भावम् एकस्तमनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादिदृग्ज्ञानत्वात् परमात्मामव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यदा सर्वगतं साक्षात् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तदात्मानोपलिप्यते यथा प्रकाशत्यक्यः कृष्णं लोकमिमं रविः क्षेत्रं क्षेत्री तदा कृष्णं प्रकाशेति भारत क्षेत्र क्षेत्रज्ञयोरेवम् अंतरं ज्ञानचक्षुषा भूत प्रकृति मोक्षं च ये विदुर्यान्ति ते परम् ओम तत्सदिति श्रीमद्भगवद्गीतासुपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे क्षेत्र क्षेत्रज्ञ विभागयो नाम त्रयोदश अध्यायः। ओम श्री